अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। दक्षिणाफ्रीकादेशे प्राप्ते सति प्रधानमन्त्रिणः नरेन्द्रमोदिनः पारम्परिकशैल्या अभवत् भव्यं स्वागतम्। जोहान्सबर्ग इत्यत्र 20 G20 इत्येतस्मिन् शिखरसम्मेलने भविष्यति असौ सम्मिलितः। सम्मेलनेन सह दक्षिणाफ्रीकादेशस्य राष्ट्रपतिना सह कुर्यात् असौ द्विपक्षीयवार्ताम्। प्रधानमंत्री मोदी ऑस्ट्रेलिया प्रधानमन्त्रिणा एंथनी अल्बनीज इत्येतेन सह जोहान्सबर्ग इत्यत्र कृतवान् मेलनम्। उभौ अपि नेतारौ वैश्विकहितसम्बद्धेषु प्रकरणेषु सविस्तरं चर्चितवन्तौ। उत्तमवेतनं, जनसुरक्षा अथ सामाजिकसुरक्षा इत्येतैः समयैः सह देशे नूतनश्रमसंहितानां प्रवर्तनम्। प्रधानमन्त्री मोदी श्रमगतं जयम् उद्घुष्टवान्। अन्ताराष्ट्रियश्रमसङ्घटनस्य महानिदेशकेन कृतं स्वागतम्। शान्तियोजनायाः स्वीकरणपरेण ट्रम्प इत्येतस्य आदेशेन धर्मसङ्कटं सम्मुखीकरोति यूक्रेन देशः। राष्ट्रपतिः ज़ेलेन्स्की इत्यसौ उक्तवान् सम्माननं न स्यात् उत संयुक्तराज्यामेरिकादेशेन सह समर्थनम्। ऑस्ट्रेलियन ओपन बैडमिंटन प्रतियोगितायां लक्ष्यसेन इत्येषः अस्ति आशा। उपान्त्यचक्रे क्रीडासमाह्वानं सम्मुखीकुर्यात् असौ चीनदेशीयेन क्रीडकेन सह भवेत् एतस्य स्पर्धा। सम्प्रति वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी G20 इत्याख्ये शिखरसम्मेलने सहभागितां कर्तुं दक्षिणाफ्रीकादेशं प्राप्नोत्। प्रिटोरिया इत्यत्र एयरफोर्स बेस वाटरक्लोफ इत्यत्र तदीयं भव्यं स्वागतं दक्षिणाफ्रीकादेशस्य पारम्परिकशैल्या अभवत्। एतस्मिन् अवधौ तत्रत्याः सांस्कृतिकविधायाः अनुपमं दृश्यं सर्वैः अक्षिसात् कृतम्। अवधानयोग्यमेतत् यत् प्रधानमन्त्रिणः मोदिनः दक्षिणाफ्रीकादेशस्य एषा चतुर्थक्रमिका आधिकारिकी यात्रा अस्ति। इतः पूर्वं प्रधानमन्त्री 16अधिक-2000 वर्षे, 18अधिक-2000 वर्षे अथ च 23अधिक-2000 वर्षे च द्वयोः ब्रिक्स शिखरसम्मेलनयोः सहभागं कृतवान् आसीत्। 14अधिक-2000 वर्षस्य अनन्तरम् एतत् तावत् 12ं G20 इत्याख्यं शिखरसम्मेलनम् अस्ति यस्मिन् प्रधानमन्त्री सहभागं करोति। प्रधानमंत्री नरेन्द्र मोदी ऑस्ट्रेलिया प्रधानमन्त्रिणा एंथनी अल्बनीज इत्येन सह जोहान्सबर्ग इत्यत्र मेलनं कृतवान्। ज्ञातमेव यत् अधुना G20 इति शिखरसम्मेलने सहभागितां कर्तुं प्रधानमन्त्री दक्षिणाफ्रीकादेशस्य यात्रायामस्ति। ऑस्ट्रेलियादेशः 20 देशानां समूहे प्रमुखसदस्यत्वेन अस्ति अथ भारतेन सह तदीयसम्बन्धाः सौहार्दपूर्णाः सन्ति। प्रधानमन्त्रिणः मोदिनः ऑस्ट्रेलिया प्रधानमन्त्रिणा सह मेलनं विभिन्नपक्षदृशा विशिष्टमस्ति। उभौ अपि नेतारौ तत्र परस्परम् अथ वैश्विकहितसम्बन्धेषु प्रकरणेषु सविस्तरं चर्चितवन्तौ। ऑस्ट्रेलिया प्रधानमन्त्रिणा मेलनक्रमे दिल्ली विस्फोटक्रमम् आलक्ष्य अथ सऊदी अरब देशे बसयानदुर्घटनायां मृतानां परिजनान् प्रति शोकवचांसि अभिव्यक्तानि। ऑस्ट्रेलिया प्रधानमन्त्री एतस्मिन् हि अवसरे भारतेन सह तदीयं गाढं सम्बन्धं पुनरपि प्रकाशितवान्। G20 इत्येतस्मिन् शिखरसम्मेलने सहभागितायै दक्षिणाफ्रीकादेशं गतं प्रधानमन्त्री मोदी यात्रायाः प्रथमे दिने दक्षिणाफ्रीकादेशस्य प्रमुखव्यवसायिनम् अथ नेस्पर्स समूहस्य अध्यक्षं कोस बेकर इत्येतम् अथ मुख्यकार्यपालकाधिकारिणं फ्रेबिजियो ब्लोसी इत्येतम् अमिलत्। What surprises me about Prime Minister Modi is how well informed he is. So we were talking digital, we were talking AI, artificial intelligence, and the effect it might have on the economy.
and he's really well informed. For example, he could brief us on what's happening in India. In February, there's going to be a big AI conference. And we also discussed with him the investments we make in India. Over the last few years, we invested 80,000 crore in India, and our intention is to double these investments. We are very excited about the potential of growth in India technology, and meeting with Prime Minister was amazing because under his leadership, the use of technology in India has been a reference for the world, and we think Naspers and Prosus can learn from India, but also contribute to invest in startups' ideas to make India a benchmark in AI globally. That's the experience we have, and we really want to invest and develop together with India. So we discussed with Prime Minister many areas to keep investing in new technologies and AI, and I'm confident we are going to keep succeeding in our investments in India. दक्षिणाफ्रीका यात्रावधौ प्रधानमंत्री मोदी प्रसिद्धानां सामुदायिक संघटनानां प्रमुखैः सह अथ प्रविधि संबद्धैः भारतीय मूलस्य उद्यमिभिः सह अपि मेलनं विहितवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मू वर्या आंध्रप्रदेशस्य प्रवासावधौ तिरुमला स्थिते भगवतः श्री वेंकटेश्वर स्वामी मंदिरे पूजानुष्ठानादिकम् अकरोत्। अथ अर्चकैः सह ध्वजस्तंभपूजनमपि असौ विहितवती। तिरुपति जनपदस्य तिरुचनूरस्थिते श्री पद्मावती मंदिरमपि असौ गतवती। ततः च तिरुमला दर्शनं राष्ट्रपतिपदासीनया कृतम्। श्री पद्मावती मंदिरे पूजायाः समनन्तरम् अर्चकाः आशीर्वादमण्डपे राष्ट्रपतिवर्यायै शेषवस्त्रगतम् अथ मन्दिरस्य प्रसादमपि प्रदत्तवन्तः। देवीचित्रमपि तत्र उपहारस्वरूपेण राष्ट्रपतिपदासीनयै प्रदत्तं गतम्। अवधानयोग्यं यत् विश्वस्य समृद्धतमस्य हिन्दूमन्दिरस्य भगवतः श्री वेंकटेश्वर स्वामी मन्दिरस्य आधिकारिकं प्रबन्धनं तिरुमला तिरुपति देवस्थानं करोति इति। उत्तम वेतनं जनसुरक्षा अथ सामाजिक सुरक्षा इत्येतैः समयैः सह देशे नूतन श्रम संहितानां प्रवर्तनम् अद्य प्रभृति जायेत। प्रधानमंत्री नरेंद्र मोदी अपि श्रमगतस्य जयस्य उद्घोषं कृतवान्। एतस्य निर्णयस्य स्वागतम् अन्ताराष्ट्रिय श्रम संघटनस्य महानिदेशकेन अपि कृतम्। केंद्रीय गृहमंत्री अमित शाहः भुजनगरस्थिते हरिपर इत्यत्र सीमा सुरक्षा बलस्य 670-तमे बटालियन कैंपस इत्यत्र सीमा सुरक्षा बलस्य 61तमे स्थापना दिवस समारोहे सहभागितां कृतवान्। केंद्रीय मंत्री अमित शाहः कार्यक्रमस्य अंतर्गतं देशस्य सीमा रक्षणार्थं तत्पराणां सीमा सुरक्षा बलस्य वीराणाम् उत्साहवर्धनं कृतवान्। असौ अवदत् यावत् सीमा सुरक्षा बलं सीमायाम् अस्ति तावत् कोऽपि अवैधरीत्या देशं प्रवेष्टुं न शक्नोति। एतेषां कारणेन एव देशवासिनः निश्चिन्ततया निद्रां कुर्वन्ति। असौ विश्वासं प्रकटितवान् यत् सीमा सुरक्षा बलस्य कल्याणार्थं प्रशासनं कथमपि पृष्ठतः नास्ति। सहैव सशस्त्र बलानाम् आधुनिकीकरणे अपि अस्माकम् अधिकम् अवधानं भवेत्। गृह विभाग ने तय किया है कि बल का अगला वर्ष अगले स्थापना दिन तक बल को आधुनिकीकरण के सभी आयामों में से युक्त कर 5 साल में बल को विश्व का सबसे आधुनिक और सबसे पैनी आक्रमण क्षमता वाला हमारा बॉर्डर सिक्योरिटी फोर्स बनाएंगे। तत्रैव ऑपरेशन सिंदूर इत्येतस्मिन् विषये गृहमंत्री अमित शाहः अवदत् यदस्माकं जनानां धर्मं पृष्ट्वा ते मारितं गताः। अथ च सीमा सुरक्षा बलस्य वीराः पाकिस्तान सेनायै समुचितं प्रतीकारम् उत्तरं वा प्रदत्तवन्तः। भारतस्य सीमा क्षेत्रे अवैध कार्याचरणस्य परिणामः अत्यन्तं दुष्करः भवति इति अभिजानन्तु सर्वे। पहलगांव में
हमारे यात्रिकों पर कायराना हमला पाक प्रेरित आतंकवादी समूहों ने किया। हमारे यात्रिकों को निर्ममता से धर्म पूछकर मारा। देश के प्रधानमंत्री जी ने तय किया कि इसका मुंह तोड़ जवाब दिया जाएगा। बीएसएफ के जवानों ने उनको जवाब देने में कोई कसर नहीं छोड़ी, कोई कसर। और इसके कारण समग्र विश्व के अंदर ये निश्चित होगा कि भारत की सीमा और भारत के सुरक्षा बलों के साथ छेड़खानी नहीं करते हैं, वरना नतीजे भुगतने पड़ते हैं। गृहमंत्री अमितशाहः गहन पुनरीक्षण क्रमम् आलक्ष्य अपि तत्र सम्भाषितवान्। तत्रासौ कथितवान् सीमा सुरक्षा बलेन देशे अवैध प्रवेशकर्तॄन् विरुध्य अनेकानि अभियानानि चालितानि। वयं च प्रत्येकम् अवैधरीत्या प्रविष्टं जनम् अन्विष्य बहिः आनयिष्यामः इति। कांग्रेस दल पक्षतः चिली देशस्य पूर्वराष्ट्रपतिपदासीनायै मिशेल बेचलेट इत्येतस्यै इंदिरा गान्धिर शान्तिपुरस्कारः प्रदत्तः इत्येतस्मिन् विषये विवादः उत्पन्नः अस्ति। बेचलेट इत्येतस्याः भारतविरोधि कार्याचरणं जानन्तः भाजपादलीयाः कांग्रेस दलमालक्ष्य प्रश्नान् कृतवन्तः। भारतीय जनता पार्टी इति दलस्य प्रवक्ता गौरव भाटिया इत्यसौ कांग्रेस दलम् आक्षिप्तवान्। असौ कथितवान् यत् कांग्रेस दलस्य वंशानुक्रमे भारतविरोधित्वमस्ति। तेन कथितं वस्तुतः या महिला प्रत्येकस्मिन् पदे भारतस्य अपयशं कर्तुं प्रयासरता आसीत् तस्यै एव इमे इंदिरा गांधी शान्तिपुरस्कारं प्रदत्तवन्तः इति। कांग्रेस पार्टी के डीएनए में, उनके रग-रग में भारत विरोधी खून बह रहा है। एक अवार्ड सेरेमनी हुई, इंदिरा गांधी प्राइज फॉर पीस, डिसआर्मामेंट एंड डेवलपमेंट फॉर 2024। सोनिया गांधी जी की उपस्थिति में मिशेल बैचलेट ये पूर्व राष्ट्रपति चिली की रही हैं, इनको पुरस्कृत किया जाता है। जिनको पुरस्कृत करा गया, ये भी क्या करती हैं? पहला, ये भारत की संप्रभुता पे प्रहार करती हैं। प्रख्यातः भारतीय बैडमिंटन क्रीडकः लक्ष्यसेनः ऑस्ट्रेलियन ओपन बैडमिंटन प्रतियोगितायाः उपान्त्यचक्रं प्राप्तवान्। लक्ष्यसेनः प्रागुपान्त्यचक्रे स्वदेशप्रतिभागिनम् आयुष शेट्टी इत्येतं पराजित्य प्रतियोगितायाः अन्तिमचरणं प्रविष्टवान्। उपान्त्यचक्रे तावत् असौ चीनदेशीयं क्रीडकं सम्मुखीकुर्यात्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।